जय देवी त्वं भगवति सुरभारति वन्दे कोमलकान्तपदावली मधुरस निस्यन्दे मन्त्रसूत्रगद्यादिषु विहरसि सोल्लासं काव्यनाट्यचम्पूभिर्वितरसि मधुहासम् तवैव महिमा विलसतु मन्मुखारविन्दे कोमलकान्तपदावली मधुरस निस्यन्दे जय देवी त्वं भगवति सुरभारति वन्दे। अयि स्वस्तिकामाः पर्वोत्सवानन्दिताः श्रोतारः सहृदयानां मनोमालिन्यं मनोदौर्बल्यं मनोवैकल्यं च दूरीकरणार्थं शारदीयो नवरात्रौ पर्व प्रसंगे सम्मोदनार्थं आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमे संस्कृतवचोभिः सदुक्तीनां प्रस्तवनार्थं मांगलिकवचोभिः भवताम् अभिनन्दनार्थं भवतीनां प्रतिस्पन्दनानां स्वागतार्थं नूतन संस्कृत जगत वार्ता प्रकटीकरणार्थं नवीनं संस्करणं च आदाय समुपस्थितोऽहं स्वस्तिवाचकः सुनीलः जोशी। अयि दत्तावधानाः निरामयकामाः मित्राणि यदि भवन्तः भवत्यश्च गृहात् बहिः उत वा जनसम्मर्दे संस्थिताः सन्ति तर्हि सदैव नियमत्रयं परिपालनीयम् अवश्यं। प्रथमं मुखच्छदं धरन्तु, द्वितीयं द्विगजमितं दौर्यं पालयन्तु, तृतीयं नियमिततया फेनकेन हस्तौ प्रक्षालयन्तु च। प्रियाः श्रोतारः, कार्यक्रमप्रवाहं महाभारतस्य शान्तिपर्वणः सुभाषितमुखेनाग्रे सारयितुं साहाय्यमाचरति मम सहयोगिनी लता एवं प्रकारेण। सत्यं नामाव्ययं नित्यम् अविकारी तथैव च सर्वधर्माविरुद्धेन योगेनैतत् अवाप्यते। नित्य एकरस, अविनाशी और अविकारी होना ही सत्य का लक्षण है। समस्त धर्मों के अनुकूल कर्तव्य पालन रूप योग के द्वारा ही इस सत्य की प्राप्ति होती है। संस्कृत साप्ताहिकी सभासदः पर्वोत्सव पालन पराः सुहृदश्च कार्यक्रमो नैरन्तर्यक्रमे नवरात्रौ पर्व प्रसंगे भगवत्याः त्रिपुरसुन्दर्याः मधुकैटभमर्दिन्याः श्रीमहादुर्गादेव्याः स्तुतिगानं मधुरकण्ठेन गायति अस्मदीय सहयोगी नरेन्द्र सेमवालः। देव्या यया ततमिदम् जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्याम् भक्त्या नता स्म विदधातु शुभानि सा नः। विश्वेश्वरी त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम्। विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर् जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवी चराचरस्य। अयि दुर्गार्चन श्लोकश्रवणपूताः श्रोतारः, अधुना वैश्विकवार्ताः श्रोतुकामाः मित्राणि जागतिक साप्ताहिकीः वार्ताः संकलय्य प्रस्तौति अस्मदीया सहयोगिनी साधना शर्मा। बिहार विधानसभा निर्वाचनस्य प्रथमचरणाय मतदानम् अस्य मासस्य 28 दिनाङ्के भविता। भाजपादलेन स्वसंकल्पपत्रं प्रसारितम्। प्रधानमन्त्रिणा ह्यः सासाराम, गया, भागलपुर जनपदेषु जनसभा आयोजिता।
कोविड-19तः सम्प्रति स्वस्थीभूता मितिः 89% अधिका जाता। अमेरिकीय राष्ट्रपति निर्वाचनात् प्राक् अमेरिकी राष्ट्रपतेः डोनाल्ड ट्रम्पस्य प्रतिद्वन्द्विनः जो बिडेनस्य च मध्ये सम्पन्नः अन्तिमः राष्ट्रपति विषयकः तर्कः। उभाभ्यां विभिन्नेषु विषयेषु स्वमतः उपस्थापितः। भारतेन चीनाय तद्देशीयः सैनिकः प्रतिदत्तः। वास्तविक नियन्त्रण रेखाम् उल्लंघ्य लद्दाखम् आयातः आसीत्। केन्द्रीय मन्त्रिमण्डलेन जम्मू कश्मीर पञ्चायतीय राज अधिनियमः 89+9% प्रवर्तितुं स्वीकृतः। रेल कर्मचारिभ्यः 29,2020 वर्षाय 870 दिवसस्य अतिरिक्त वेतनांशं लप्स्यते। अनेन 11.58 लक्ष रेल कर्मचारिणः लाभान्विताः भविष्यन्ति। कोरोना समयेऽपि निश्चित दूरीं निधाय दुर्गापूजा मञ्चः निर्मीयते। पश्चिमबंगाले अन्तर्जालमाध्यमेन प्रधानमन्त्रिणा नवरात्रि कार्यक्रमे भागः गृहीतः। अयि संस्कृताभिमानिन्यः मातरः स्वसारश्च ज्ञान विज्ञान निदर्शनी इत्याख्ये साक्षात्कार प्रभागे अतिथिरूपेण समुपस्थितास्ति संस्कृत भवितव्यं ऋतंभरा सर्वगन्धा हितकारिणी चेत्यादिषु पत्रिकासु निरन्तर शब्द चिकित्साकर्त्री काव्यकुञ्जकुले वरिष्ठा कवयित्री डॉ लीना रस्तोगीवर्या। अस्मिन् प्रसंगे स्वस्तिवाचकेन भट्टराई युवराजेन साधितः ज्ञान विज्ञान प्रज्ञान मीमांसा परं सम्भाषणं कर्णगोचरीक्रियतां भवद्भिः। अद्य अस्माभिः साकं संस्कृत मराठी भाषयोः कवयित्री डॉ लीना रस्तोगी महोदया उपस्थितास्ति। स्वागतं व्याहरति भवत्यै युवराजोऽयं संस्कृत साप्ताहिकेति कार्यक्रमेऽस्मिन्। नमस्ते युवराजवर्य। डॉक्टर रस्तोगी महोदये, सर्वादौ ज्ञातुमिच्छामि यत् भवती नागपुर स्थितायाः संस्कृत भाषा प्रचारिणी सभायाः अध्यक्षा वर्तते। संस्थेयं देशे विद्यमानासु पुरातन संस्कृत सेवी संस्थासु प्रायः 75 वर्ष पुरातनी संस्कृत सेवा परा अन्यतमा संस्था विद्यते। कृपया अस्याः संस्कृत सेवायाः सुदीर्घ स्वर्णिम यात्रां संक्षिप्य श्रोतृजनेभ्यः प्रतिपाद्यताम्। सुष्ठुपृष्टं भवतः। याथाख्येन संस्कृत सेवा परा एव इयं संस्था 70-वर्षीया संस्था इयं। डॉ भवानी शंकर नियोगीवर्याः, प्रज्ञाभारती वर्णेकर महाभागाः, डॉ के.आर. जोशी महाभागाः, डॉ वराड पाण्डेवर्यः इति प्रथित यशस्कैः अस्याः सभायाः अध्यक्षपदं विभूषितमासीत्। बहवः खलु आयामाः अस्याः संस्थायाः। सर्वप्रथमं तु वदामि संस्कृत भवितव्यम् इति साप्ताहिकस्य विषये। निरन्तरं 70 वर्षाणि प्रकाश्यमानम् इदम् एकमेव संस्कृत साप्ताहिकं जगति। प्रज्ञाभारती वर्णेकरः अस्य प्रथमः सम्पादकः। तदनु डॉ के.आर. जोशी, डॉ अयाचित, डॉ चांदे, डॉ पत्तर्किने इत्यादिभिः सम्पादनकार्यं सुष्ठु निर्व्यूढम्। तेषु प्रज्ञाभारती वर्णेकर महाभागाः, के.आर. जोशी महाभागाश्च राष्ट्रपति पुरस्कारमपि प्राप्तवन्तः संस्कृतसेवार्थम् इति साभिमानं ज्ञापयितुकामाहम्। डॉक्टर लीना रस्तोगी वर्ये, भवत्याः संस्कृत मराठी भाषयोः स्नातकोत्तरोपाधिः अधिगता। अतः भवती संस्कृत मराठी भाषयोः छन्ददृशा, व्याकरणदृशा, ध्वनिविज्ञानदृशा च विद्यमानं साम्यं प्रतिपाद्य श्रोतृजनानां ज्ञानवर्धनं करोतु कृपया। मराठी भाषायां कवीनां सन्तकवि, पन्तकवि, तन्तकवि इति विभाजनमस्ति। तत्र सन्तकविभिः यथा ज्ञानेश्वर, तुकाराम, रामदास आदिभिस्तु संस्कृतछन्दसां प्रयोगः विरलतया एव कृतः। प्रायः ओवी, अभङ्गादि मराठी छन्दस्सु एव तेषां रचनाः दृश्यन्ते। अनन्तरं पन्तकविः। पन्तकविर्नाम पण्डितकवयः। तत्र वामनपण्डित, रघुनाथपण्डित आदयः पूर्णतया संस्कृतछन्दसामेव प्रयोगं कुर्वन्ति स्म। तेषां शब्दावली अपि संस्कृतप्रचुरा आसीत्। अन्ये तु तन्तकवयः।
तेषां रचनासु उभयविधः प्रयोगः प्राप्यते। प्रामुख्येन तन्तुवाद्यैः सह तेषां रचनाः गीयन्ते स्म, परन्तु अद्यतनीयाः कवयस्तु छन्दोबन्धनं नैव वाञ्छन्ति। प्रायः मुक्तच्छन्दाः एव तेषां रचनाः। परञ्च मराठीव्याकरणं तु पूर्णतया संस्कृतव्याकरणमेव अनुसरति। विभक्तिविचारः तद्धितकृदन्तादिविचारस्तु तथैव वर्तते यथा संस्कृते। डॉक्टर लीना महोदय, अस्य सम्भाषणस्य अन्तिमे क्रमे इदं ज्ञातुमिहे यत् संस्कृत भवितव्यम् इत्याख्यस्य साप्ताहिकस्य संस्कृत वार्तापत्रस्य भवती प्रधान सम्पादिका अस्ति। तद्विषये प्रतिपादयतु कृपया। पश्यन्तु, प्रथममेव उक्तमासीत् मया यत् संस्कृत भवितव्यस्य सम्पादकपरम्परायां प्राप्त राष्ट्रपति पुरस्काराणां विद्वज्जनानां नामानि विराजन्ते। गत 15 वर्षेषु अहं तस्मिन् पदे अस्मि। अस्माकं पत्रिका लघुकलेवरा, तथापि तत्र वैचारिकलेखानां, कथाकवितानां, बालोपयोगिसाहित्यस्य च समावेशः अस्तु। वर्तमानराजनीतेः, सामाजिकसमस्यानां च विषये विचारमन्थनं भवतु इति सूक्ष्मेक्षिकया पश्यति अस्माकं सम्पादकमण्डलम् इत्येव अस्य साप्ताहिकस्य परम्परा अस्ति। डॉक्टर लीना रस्तोगी महोदये, आकाशवाणीं समेत्य समस्तोऽपि सहृदय संस्कृत समाजः भवत्यै जीवेत शरदः शतम् इति मङ्गलं कामयते। धन्यवादाः। अहमपि भवते आकाशवाण्यै चापि धन्यवादान् ज्ञापयामि। डॉक्टर लीना रस्तोगी वर्यायाः भट्टराय युवराजस्य प्रेरणाप्रदं सम्भाषणमिदम् अस्मभ्यम् अपूर्वा शक्तिं प्रदद्यात् इति आशापूर्वकं कार्यक्रमस्य अग्रिमे क्रमे प्रवेशामः वयम्। अयि संस्कृत ऋत्विजः मनोज्ञा वार्ता श्रवण कौतुकान्तकरणाश्च अधुना संस्कृत दिग्दर्शिनी प्रभागे अनुष्ठितान् संस्कृत कार्यक्रमान् एकत्रीकृत्य संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। गुजरात विश्वविद्यालयेन सम्बद्धस्य एलडी कला महाविद्यालयस्य संस्कृत विभागेन 7 दिवसीयः अन्तर्जालीयः अन्ताराष्ट्रिय परिसंवाद कार्यक्रमः समायोजितः। कोरोनाकाले संस्कृतम् इत्याख्यस्य कार्यक्रमस्य संयोजकः प्रोफेसर गजेन्द्र कुमार एस पण्डा प्रावोचत् यदस्मिन् परिसंवादे 87 राष्ट्राणि 22 कुलपतयः 2 राज्यपालौ सपादेकशतं विद्वांसश्च भागमभजन्। सद्य एव असमराज्यस्य सिलचरस्थ गुरुचरण महाविद्यालयेन संस्कृत भारत्याः पूर्वोत्तर प्रखण्डस्य संयुक्त तत्त्वावधाने वर्तमान समाजे संस्कृताध्ययनस्य प्रासंगिकता इति विषयम् अवलम्ब्य एकदिवसीया अन्तर्जालीया परिचर्चा संगोष्ठी समायोजिता, यत्र पोलेण्ड नेपाल भारत देशानां प्रतिष्ठितैः विद्वद्भिः भागो भजितः। त्रिवर्षीयः संस्कृतबालो दिशार्थ महाजनः ऐषमः वैश्विक बालोपलब्धि पुरस्कारं व्यजयत्। ड्रीम अचीवर्स इत्यनया संस्थया अयं पुरस्कारः दिशार्थाय प्रदास्यते। भारतीय सांस्कृतिक सम्बन्ध परिषद इण्डोनेशियायां 12 दिवसीय संस्कृत सम्भाषण शिबिरम् आयोजयिष्यते। अयि बालगीत तरंगिणीं श्रोतुकामाः प्रियाः बालमनोगीतिका प्रस्तूयते तावत् बालमनोवल्लरी प्रभागे भवतां समेषां बालानां च मनोमोदाय सांगली महाराष्ट्रतः वेदिका संस्कृत रायम् इत्यस्य सौजन्येन कमलं विकसति सुन्दर सरसि क ख ग घ घ कमलं विकसति सुन्दर सरसि क ख ग घ घ चटकः गायति चिउ चिउ गीतं च च ज ज चटकः गायति चिउ चिउ गीतं च च ज ज टन् टन् नादं करोति घण्टा
भाषाशास्त्र भिषजः श्रोतारः अत्र मम सहयोगिनी मुदिता वेतालः सम्प्रस्तौति राष्ट्रियैक्य द्योतकं संस्कृत हिन्दी असमिया भाषात्रय संगमम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागे निशम्यतां तावत्। प्रथमं वाक्यमस्ति एकस्मिन् वर्षे 6 ऋतवो भवन्ति। पहला वाक्य है एक साल में 6 ऋतुएं होती हैं। असमिया में एटा बोसोरो 6टा ऋतु थके। द्वितीयं वाक्यमस्ति मासद्वये एकः ऋतुः प्रचलति। दूसरा वाक्य है 2 महीने तक एक ऋतु रहती है। असमिया में 2टा महालोई एटा ऋतु सोले। तृतीयं वाक्यमस्ति आश्विन कार्तिक मासयोः शरद ऋतुः भवति। तीसरा वाक्य है आश्विन और कार्तिक मास में शरद ऋतु रहती है। असमिया में आहिनारु काति महत् हळद ऋतु थके। चतुर्थं वाक्यमस्ति कार्तिक मासस्य पूर्णिमा शरद पूर्णिमा कथ्यते। चौथा वाक्य है कार्तिक माह की पूर्णिमा को शरद पूर्णिमा कहते हैं। असमिया में काति माहर पूर्णिमा हळद पूर्णिमा बोले। पंचमं वाक्यमस्ति शरद पूर्णिमायां चंद्रमसः कान्तिः सर्वाधिका शीतला भवति। पांचवा वाक्य है शरद पूर्णिमा की रात चंद्रमा की किरणें सर्वाधिक शीतल रहती है। असमिया में हळद पूर्णिमा राति जोनो और किरण बोर हकलो तो कोई बेसी हितोल थके। अयि अन्वीक्षणपराः बान्धवः इदानीम् आन्वीक्षिकी प्रभागे अस्मिन् सप्ताहे ऑक्टोबर मासे घटितानाम् ऐतिह्यघटनानाम् उल्लेखः क्रियते भवतां संस्मरणाय। 19 दिनाङ्के संस्कृतज्ञस्य लोकसन्तस्य पद्मविभूषण विभूषितस्य पाण्डुरङ्गशास्त्री अठावलेवर्यस्य जनिदिवसः आमानितः। 22 दिनाङ्के वेदान्तिनः पूज्यस्वामिनः रामतीर्थस्य प्रादुर्भावदिवसः परिपालितः। 23 दिनाङ्के स्वतन्त्रतासेनानिन्याः कर्णाटकवीराङ्गनायाः रानी चेन्नम्मा इत्यस्याः जन्मदिवसो मानितः। अपि च 24 दिनाङ्के गान्धीवादिनः श्रीधर्मपालस्य पुण्यतिथिः परिपालिता। अयि प्रियाः श्रोतारः भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला जाता साम्प्रतम्। संस्कृत साप्ताहिकीति कार्यक्रम प्रतिक्रियाः भवद्भिः प्रेषणीयाः सर्वतो भावेन। अतः ईमेल संकेतं वच्मि sanskritsaaptahiki@gmail.com। अक्षरक्रमानुसारं पुनः वदामि इत्थं SANSKRITSAAPTAAHIKEE@gmail.com इति। अग्रिमे सप्ताहे पुनः उपस्थास्यामहे वयं। नमो नमस्ते।